ஸ்ரீ ஆதிசங்கர பகவத்பாதர் அருளிய ஸ்ரீ சௌந்தர்ய லஹரி. இதில் மொத்தம் 100 ஸ்லோகங்கள் உள்ளன. 1 முதல் 41 ஸ்லோகம் வரை ஆனந்த லஹரி என்றும், 42 100 ஸ்லோகம் வரை சௌந்தர்ய லஹரி என்றும் அழைக்கப்படுகிறது. பூமௌ ஸ்கலிதபாதானாம் பூமிரேவாவலம்பனம் த்வயி ஜாதாபராதானாம் த்வமேவ சரணம் சிவே. சிவசக்த்யா யுக்தோ யதி பவதி சக்தः பிரபவித்தும் ந சேதேவம் தேவோ ந கலு குஷலஸ்பந்தித்துமபி. அத்தஸ்வாம் ஆராத்யாம் ஹரிஹரவிரிஞ்சாதிபிரபி பிரணந்தும் ஸ்தோத்தும் வா கதமக்ருத புண்ணிய பிரபவதி. தனீயாம் சம்பாம்சும் தவ சரண பங்கேருஹபவம் விரிஞ்சி சஞ்சின்வன் விரச்சயதி லோகான விகலம். வஹத்யேனம் சௌரிஹி கதமபி சஹஸ்ரேன சிரசாம் ஹரசம்க்ஷுத்யைனம் பஜதி வசிதோ தூலன விதிம். அவித்யானாம் அந்தஸ்திமிரமிஹிர த்வீபநகரி ஜடானாம் சைதன்ய ஸ்தபகமகரந்தஸ்ருதிஜரி. தரித்ராணாம் சிந்தா மணிகுணனிகா ஜன்மஜலதௌ நிமக்னானாம் தம்ஸ்ட்ரா முரரிபுவராஹஸ்ய பவதி. த்வதன்யப்பாணிभ्याम् அபயவரதோ दैवतगणः त्वमेका नैवासि प्रकटितवरा भीत्यभिनया. भयात्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ. हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुराणारी भूत्वा पुररिपुमपि क्षोभमनयत्. स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्त प्रभवति हि मोहाय महता. धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदा योधनरतः. तथापि कः सर्वं हिमगिरिसुते कामपि कृपाम् अभाङ्गाते लब्ध्वा जगदिदमनङ्गो विजयते. त्वनत्काञ्चीधामा करिगळभकुम्भस्तननता परीक्षीणा मध्ये परिणतशरश्चन्द्रवदना. धनुर्बाणान् पाशं शृणिमपि ददाना करतलैः पुरस्तादास्तां नः पुरमतितुराहो पुरुषिका. सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे. शिवाकारे मञ्जे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरी. महीमूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वादिष्ठाने हृतिमरुतमाकाशमुपरि.
मनोऽपि भ्रूमध्ये सकलमभिभित्वा कुलपतं सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसां नायमहसः अवाप्य स्वां भूमिं भुजगनिभमद्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवदिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भो नवभिरभिमूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रत्रिवलय त्रिरेकाभिः सार्धं तव चरणकोणापरिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकण्ये तुलयितुं कवीन्द्राकल्पन्ते कथमपि विरिञ्जी प्रभृतयः यदा लोकौत्सुक्यात् अमरललना यान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिशसायुज्य पदवीं नरं वर्षीयांस्तं नयनविरसं नर्मसूजडं तवापाङ्गालोके पतितमनुदावन्ति शतशः गलद्वेणीबन्धाः कुचकलशविस्रस्तसिचया हठात्रुट्यत्काञ्चो विगलिदधुकूला युवतयः शितौ षट्पञ्चाशत् द्विसमधिकपञ्चाशदुदके हुताशे द्वाषष्टि चतुरधिकपञ्चाशदनिले दिवि दृष्टत्रिंशत् मनसि च चतुष्षष्टिरिति ये मयूका तेषामप्युपरि तव पादाम्बुजयुगम् शरश्चोत्स्ना शुद्धां शशियुधजटाजूटमकुटां वरत्रासत्रान् स्फटिकघटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरत्राक्षां मधुरिमधुरीनाफनितयः कवीन्द्राणां चेतः कमलवनबालादपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्जिप्रेयस्याः तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभित्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महता भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमला मोदमधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वां ऊर्वीं अरुणिमणिमग्नां स्मरति यः भवन्तस्यत्रस्य द्वनहरिणशालीननयना सहोर्वश्यावश्याः कति कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगम् अधस्तस्य तददो हरार्धं ध्यायेद्य हरमहिषिते मन्मथकलां ससद्यः संक्षोभं
नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगां किरन्ति मङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्दाधिप इव ज्वरपृष्ठान् दृष्ट्या सुकयति सुधाधारसिरया तटिल्लेका तन्वीं तपनशशिवैश्वानरमयीं निषन्नां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तो ददति परमानन्दलहरीं भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदां त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भो अपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवती रुद्रक्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदितमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोः भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादो द्वहनमणिपीठस्य निकटे स्थिता हि यते शश्वत् मुकुलितकरो तं समकुटाः विरिञ्जि पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनम् वितन्त्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सती त्वत्पतिरसौ जपो जल्पशिल्पं सकलमभिमुद्रा विरचना गदिप्रादक्षिण्यक्रमणम् अशनाम्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मा प्रणदिशा सपर्यापर्यायस्तव भवतु यन्मे विलसितम् सुधामपि आस्वाद्य प्रतिभय जरा मृत्युहरिणीं विपद्यन्ते विश्वे विदिशदमकाद्यादिविशदः करालं यक्ष्वेलं कबलिदवदः कालकलना न शम्भो तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहरपुर कैडबबिदः कठोरे कोटीरे स्खलसि जगिजम्बारिमकुटम् प्रणम्रेष्वेतेषु प्रसवमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्ति विजयते
स्वदेहोद्भूताभिः कृणिभिः अणिमाद्याभियभितः निषेव्ये नित्ये त्वामह मिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयन समृद्धिं तृणयतो महासंवर्ताग्निः विरचयदि नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमधिसन्धाय भुवनं स्थितत्तत्तत्सिद्धि प्रसवपरतन्त्रै पशुपतिः पुनस्त्वन्निर्बन्धादखिल पुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदितम् शिवशक्ति काम क्षितिरत रविशीतकिरणः स्मरोऽहं सशक्रः तदनु च परामारहरयः अमीहृल्लेखाभिः तिसृभिः अवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं तृतीयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्ता मणिगुणनिबन्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः शरीरं त्वं शम्भोः शशिमिहिरवक्षोर्हयुगं तवात्मानं मन्ये भगवदि नवात्मानमनघम् अतः शेषीत्ययम् उभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसी मरुत्सारतिरसि त्वमापत्स्त्वं भूमिस्त्वयि परिणतायां नहि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवतिभावेन बिभृशे तवाज्ञाचक्रस्तं तपनशशिकोटीयुतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति हि बालोकभुवने विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमानव्यवसितां ययो कान्त्या यान्त्याः शशिकिरणसारूप्यसरणे विदुत्तान्तद्वान्तां विलसति चकोरीव जगति समुन्मीलत्संवेत् कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापात् अष्टादश गुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमद्यपय इव तव स्वादिष्टाने हुतवहम् अधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महसि क्रोधकलिते दयाद्राया दृष्टिः शिशिरमुपचारं रचयति तडित्वन्तं शक्त्या तिमिरपरिपन्थी स्फुरणया स्फुरन्नानारत्नाभरण
परिणदेन्द्रधनुषम् तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्याम् एताभ्याम् उदयविधिम् उद्दिश्य दयया सनाताभ्याम् जग्गे जनकजननी मज्जगदितम् गदैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छाया चूरणशबलं चन्द्रशकलं धनुःशौणासीरं किमिति न निबध्नाति दिशना दुनोत्तुद्वान्तं नस्तुलितदलितेन्दीवरवनं घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये बलमतनवाटी विटपिना तनोतु क्षेमं नस्तव वदन सौन्दर्यलहरी परिवागस्त्रोत सरणिरिव सीमन्दसरणी वहन्ती सिन्दूरं प्रबलकबरी भारतिमिर द्विषां बन्दी कृतमिव नवीनार्ककिरणम् अराळै स्वाभाव्यात् अलिकलभसश्रीबिरलकैः परीतं ते वक्त्रं परिहसति पङ्गेरुहरुचिम् दरस्मेरे यस्मिन् दशनरुचि किञ्जल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहनचक्षु मधुलिहः ललाटं लावण्य द्युतिविमलम् आभाति तव यत् त्विदीयं तन्मन्ये मकुटघटितं चन्द्रशकलम् विपर्यासन्न्यासात् उभयमपि सम्भूय च मितः सुधालेपस्यूति परिणमतिराकाहिमकरः भ्रुवौ बुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनी त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् धनुर्मन्ये सव्ये तरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहसूते सव्यं तव नयनमर्कात्मकतया त्रियामां वामं ते सृजति रजनी नायकतया तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः समादत्ते सन्ध्यां दिवसनिशयोः अन्तरचरीम् विशाला कल्याणी स्फुटरुचिः अयोध्याकुवलयैः कृपाधारा धारा किमपि मधुरा आभोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भ स्तवगमकरन्दैकरसिकं
कटाक्षव्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूयासंसर्गात् अलिकनयनं किञ्चिदरुणम् शिवे शृङ्गारार्द्रा तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशनयने विस्मयवती हराहिभ्यो भीता सरसिरुहसौभाग्यजननी सखी शुष्मेराते मयि जननि दिष्टिः सकरुणा गते कर्णाभ्यर्णं गरुत इव पक्ष्माणि ददति पुराम्बे तु चित्त प्रशमरसविद्रावणफले इमे नेत्रे गोत्रा दरपदी कुलोत्तंसकलिके तव आकर्णाकृष्ट स्मरशरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यधिकरितलीलाञ्जनतया विभाति त्वन्नेत्र त्रितयमिदमीशानदयिते पुनस्त्रष्टुं देवान् द्रुहिणहरिरुद्रान् उपरतान् रजःसत्त्वं बिभ्रत्तम इति गुणानां त्रयमिव पवित्रीकर्तुं न पशुपति पराधीनहृदये दयामित्रैः नेत्रैः अरुणधवलश्यामरुचिभिः न दशोणो गङ्गा तपनतनयेति ध्रुवमुं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयनपैशून्यचकिता निलीयन्ते तोये नियतमनिमेषा शफरिकाः इयं च श्रीर्बद्ध चतपुटकवाटं कुवलयं जहाति प्रत्यूषे निशिच विकटय्य प्रविशति दृशाद्रादीयस्य दरदलितनीलोत्पलरुचा दवीयांसं दीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिरियता वने वाह्रं ये वा समकरनिपातो हिमकरः अराळं ते पाळि युगळमगराजन्यतनये न केशमादत्ते कुसुमशरकोदण्डकुतुकम् तिरश्चीनो यत्र श्रवणपदमुल्लङ्घ्य विलसन अभाङ्गव्यासङ्गो दिश दिशरसन्दानदिशना स्फुरद्गण्डाभोग प्रतिफलितताडङ्गयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् यमारुह्य द्रुह्यति अवनिरतम् अर्केन्दुचरणं महावीरो मार प्रमथपतये सज्जितवते सरस्वत्या सूक्तिः अमृतलहरी कौशलहरीः पिबन्त्या शर्वाणि श्रवणचुलुकाभ्याम् अविरलम् चमत्कारश्लाघा
चलितशिरसकुण्डलगनो जनत्कारैस्तारैः प्रतिवचनमाचष्टैव ते। असौ नासावंशः तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीय फलतु फलमस्माकमुचितम्। वहत्यन्तर्मुक्ताः शिशिरकरनिश्वासगलितं समृद्ध्या यत्तासां बहिरपि स मुक्ता मनिदरः। प्रकृत्या रक्तायास्तव सुदतिदन्दच्छतरुचे प्रवक्षे सादृश्यं जनयतु फलं विद्रुमलता। न बिम्बं तद्बिम्ब प्रतिफलनरागात अरुणितं तुलामद्यारोढुं कथमिव विलज्जेत कलया। स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबतां चकोराणामासीत् अधिरसतया चञ्जुजडिमा। अतस्ते शीतांशो अमृतलहरीम् आम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि वृषं काञ्जिकदिया। अविश्रान्तं पत्योर्गुणगणकथा म्रेडनजपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा। यदग्रासीनायाः स्फटिकदृशदत्तच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा। रणे जित्वा दैत्यान् अपहृद शिरस्त्रैकवचिभिः निवृत्तै चण्डांश त्रिपुरहर निर्माल्य विमुखैः। विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मातस्तव वदनताम्बूलकबलाः। विभञ्च्या गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने। तदीयैर्माधुर्यैरपलपिततन्त्रीकलरवां निजां वीणां वाणी निचलयति चोलेन निभृतम्। कराग्रेण स्पृष्टं तुहिनगिरिना वत्सलतया गिरीशेणोदस्तं मुहुः अदरपानाकुलतया। करग्राह्यं शम्भोः मुखमुकुरवृन्तं गिरिसुते कथं कारं ब्रूम तव चुबुकम् औपम्यरहितम्। भुजाश्लेषा नित्यं पुरदमयिदुः कण्डकवती तव ग्रीवा दत्ते मुखकमलनालश्रियम् इयम्। स्वतश्वेता काला गुरुबहुलजम्बालमलिना मृणालीलालित्यं वहति यददोहारलतिका। गले रेखातिस्त्रो गतिकमकगीतैकनिपुणे विवाहव्यानद्द प्रगुणगुणसङ्ख्या प्रतिभुवः। विराजन्ते नानाविध मधुरराग आकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते। मृणाली मृद्वीनां तव भुजलतानां चतुसृणां चतुर्भिः सौन्दर्यं सरसिजभवस्तौति वदनैः। नकेभ्य सन्त्रस्य न प्रथममतनात् अन्धकरिपोः चतुर्णां शीर्षाणां
समम् अभयहस्तार्पणधिया नकानामुद्योतै नवनलिनराहं विहसतां कराणां ते कान्तिं कथयाम कथमुमे कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मी चरणतललक्षारसचनं समं देवी स्कन्द द्विपवदनपीतं स्तनयुगं तवेदं नक्केदं हरतु सततं प्रस्नुतमुखं यदा लोक्य आशङ्का कुलितहृदयो हासजनकः स्वकुम्भौ हेरम्ब परिमृशति हस्तेन जडिति अमूते वक्षोजौ अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसि नः पिबन्तौ तौ यस्मात् अविदितवधू सङ्गरसिकौ कुमारावद्यापि इत्वृदवदनक्रौञ्चदलनौ वहत्यम्ब स्तम्भेर मदनुजकुम्भप्रकृतिभिः समारब्धां मुक्तामणिभिः अमलां हारलतिकां कुचाभोगो बिम्बाधर रुचिभिः अन्तशबलितां प्रतापव्यामिश्रां पुरतमयिदुः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयःपारावार परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशु आस्वाद्य तव यत् कवीनां प्रौढानामजनी कमनीयः कवयिता हरक्रोधज्वाला बलिभिः अवलीढेन वपुषा गभीरे तेनाभिसरसि हृदसङ्गो मनसि जः समुत्तस्थौ तस्मात् अचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदेतत् कालिन्दी तनुतर तरङ्गाकृतिशिवे कृशे मध्ये किञ्चिज्जननी तव यद्भाति सुधियां विमर्दात् अन्योन्यं कुचकलशयोः अन्तरगतं तनुभूतं व्योम प्रविशदिवनाभिं कुहरिणीं स्थिरो गङ्गावर्तः स्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमशरतेजो हुतभुजः रतेर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धे गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्ते नारी तिलकशनकैः त्रुट्यत इव चिरं ते मध्यस्य त्रुटिततटिनी तीरतरुणा समावस्थास्तेम्नो भवतु कुशलं शैलतनये कुचौ सद्यस्विद्यत्तट घटितकूर्पासविदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गात् अलमिति वलग्नं तनुभुवा त्रिदानद्दं देवी त्रिवलिलवली वल्लिभिरिव गुरुत्वं विस्तारं
क्षितितरपति पार्वती निजात् नितम्बाता चित्य द्वैहरणरूपेण निददे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्बप्राग्भार स्थगयति लघुत्वं नयति च करीन्द्राणां शुण्डान् कनककदलीकाण्डपटलीम् उभाभ्याम् ऊरूभ्याम् उभयमपि निर्जित्य भवती सुवृत्ताभ्यां पत्युः प्रणतिकठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्गेते विषमविशिको बाडमकृत यदग्रे दृश्यन्ते दशशरफलपादयुगळी नकाग्रजग्मान सुरमकुटशानैकनिशिताः श्रुतीनां मूर्धानो ददति तव यौ शेखरतया ममाप्येतौ मात शिरसि दयया देहि चरणौ ययोपाद्यं पात पशुपति जटाजूटतटिनी ययो लाक्षा लक्ष्मी अरुणहरिचूडामणिरुचिः नमो वाक्कं ब्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसाल्लक्तकवते असूयति अत्यन्तं यदभिहननाय स्पृहयते पशूनामीशान प्रमदवनकङ्गेलितरवे मृषा कृत्वा गोत्र स्खलनमत वैलक्ष्यनमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतम् उन्मूलितवता तुलाकोटिक्वानैः किलिकिलितमीशानरिपुना हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणां निशिचरमभागे च विशदौ वरं लक्ष्मीपात्रं श्रियमती सृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम् पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भि कठिनकमटी कर्परतुलां कथं वा बाहुभ्याम् उभयमनकाले पुरबिदा यदादायन् यस्तं दृशति दयमानेन मनसा न कैनाकस्त्रीणां करकमलसङ्कोचशशिभिः तरूणां दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलय कराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशमन्नाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् अमन्दं सौन्दर्य प्रकरमकरन्दं विकिरति तवास्मिन् मन्दार स्तबगसुबके यातु चरणे निमज्जन्मज्जीव करणचरणषट्चरणताम् पदन्यासक्रीडा परिचयम् इवारब्धुमनसः
स्खलन्तस्ते केळं भवनकलहंसा न जहति अतस्तेषामशिक्षां सुभगमणिमञ्जीररणित चलाता चक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्जत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिवस्वच्छाया घटितकपटप्रच्छदपटः त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरी शृङ्गारो रस इव दृशां दोग्धिकुतुकम् अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशदुपलशोभाकुचतटे वृषं तन्वी मध्ये पृथुरुरसिजा रोगविषये जगत्त्रातुं शम्भोर्जयति करुणा काचिदरुणा कलङ्गकस्तूरी रजनिकरबिम्बं जलमयं कलावीकर्पूरैर्मरकदकरण्डं निबिडितम् अतस्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबडयति नूनं तव कृते पुरारातेरन्त पुरमसि ततस्वच्चरणयोः सपर्यामर्यादा तरलकरणानामसुलभा तथा हीयते नीताः शतमकमुखाः सिद्धिमतुलां तव द्वारोपान्तस्थितिभिः अनिमाद्याभि अमराः कलत्रं वैदात्रं कति कति भजन्ते न कवयः श्रियो देव्या कोवान् भवति पतिकैरपि धनैः महादेवं हित्वा तव सती सतीनामचरमे कुचाभ्यामासङ्ग कुरवकतरोरपि असुलभः गिरामाहुर्देवीं द्रुहिणगृहिणीम् आगमविदो हरे पत्नीं पद्मां हरसहचरीम् अद्रितनयां तुरीया कापि त्वं दुरधिगमनिस्सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषी कदा काले मातः कथय कलिता लक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्नेजनजलम् प्रकृत्या मूकानामपि च कविता कारणतया कदा दत्ते वाणी मुखकमलताम्बूलरसतां सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रते पातिव्रत्यं शिथिलयति रम्येन वपुषा चिरं जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिक्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रो फलजललवैरर्घ्यरचना स्वकीयैरम्बोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिर्तव जननि वाचां स्तुतिरियम्